शुभमुहूर्तोऽस्तु ॐ तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव गौरीपदे तेऽङ्ग्रियकं स्मरामि ॐ हृद्यास्महव्यैर्नमसो भसद्य मित्रं देवं मित्रधेयं नास्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम चलदश्च वीराः उत्तरोत्तरा అందరూ కూడా చేతులు జోడించండి, శిరస్సు కిందకి దించండి. అందరూ కూడా చెప్పండి. వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ మమ సర్వ కార్యే. అథా మహానవరాత్రి మహోత్సవ దివసేన దుర్గాష్టమి పర్వదినే तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ तत्पुरुषाय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात्। अग्निप्रतिष्ठापन मुहूर्तः शुभमुहूर्तो अस्तु। ॐ चत्वारि शृङ्ग अस्य पादाब्धे शीर्षे सप्तहस्तासो अस्य श्रिताबद्धो वृषभोरोरवीति महोदिवो मात्यागुम् आविवेशः। ॐ अग्ने नमः। ॐ ध्यायामि, ध्यानं समर्पयामि, आवाहयामि, आसनं समर्पयामि, पादयोः पाद्यं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि। ॐ अग्नये नमः। ॐ उतवाहनाय नमः। ॐ उदासिने नमः। ॐ कृष्णवर्तने नमः। ॐ देवमुखाय नमः। ॐ सप्तजिह्वाय नमः। ॐ वैश्वानराय नमः। ॐ जातवेदसे नमः। मध्ये यज्ञपुरुषाय नमः। आग्नेयदिग्भागे अग्निमावाहयामि, स्थापयामि, पूजयामि। नवग्रह इदं नमः। गणपतिमलाख्यं करिष्ये। ॐ गणानां त्वा गणपतिं नमामहे। कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नो दिवस्येदसादनं स्वाहा। ॐ गणानां त्वा गणपतिं नमामहे। कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद